शनि अष्टकं विनियोगः। ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरविद्यवते जपे विनियोगः। दशरथ उवाच कौरवो अनन्तकौरवद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरा असुराः किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नगेन्द्राः पशवो मगेन्द्राः वन्या च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा क्षीरातिमन्त्रे निजवासवे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय। अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते। शनि अष्टकं विनियोगः। ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः
श्रीशनैश्चरपीत्यवथे जपे विनियोगः। दशरथ उवाच को वो अनन्तको व्योद्वयमोऽथ बभ्युः कृष्णः शनिः पिङ्गलमन्दसोभिः नित्यां स्मरतो यो हरते च पीवाम् तस्मै नमः श्रीरविनन्दनाय। सुरा असुराः किं पुरुषो नगेन्द्वा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नगेन्द्राः पशवो मगेन्द्राः वन्याश्च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा पीरातिमन्ते निजवासवे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय। अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवेश पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते। शनि अष्टकं विनियोगः। ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरपीत्यवथे जपे विनियोगः। दशरथ उवाच को वो अनन्तको व्योद्वयमोऽथ बभ्युः कृष्णः शनिः पिङ्गलमन्दसोभिः
नित्यां स्मरतो यो हरते च पीवां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो नगेन्द्वा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्या च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्रद्वेगाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा पीवातिमन्त्रे निजवासवे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रेः पशुबान्धवेश पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते शनि अष्टकं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कौरवो अनन्तकौरवद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यां स्मरतो यो हरते च पीवां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो नगेन्द्वा गन्धर्वविद्याधरपन्नगाशो
पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्याश्च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा क्षीरातिमन्त्रे निजवासवे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रेः पशुबान्धवेश पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते शनि अष्टकं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच को वो अनन्तको वोद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरा असुराः किं पुरुषो नगेन्द्वा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्याश्च कीटपतङ्गभङ्गाः
पीडयान्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्रद्वेगाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि पीडयान्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा पीबातिमन्ते निजवासवे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते शनि अष्टकं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कौरवो अनन्तकौरवद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्या च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्रद्वेगाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि
पीडयान्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा श्रीरातिमन्त्रे निजवासवे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हरते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रेः पशुबान्धवेश पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते शनि अष्टकं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कौरवो अनन्तकौरवद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरा असुराः किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्या च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्रद्वेगाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा
पीबातिमन्ते निजवासवे च तस्मै नमस्वीरभिनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हवते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते शनि अष्टकं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच को वो अनन्तको वोद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरा असुराः किं पुरुषो नगेन्द्वा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नगेन्द्राः पशवो मगेन्द्राः वन्याश्च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलव्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा पीबातिमन्ते निजवासवे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले
यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय। अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवादेश नरः सुखी स्यात्। गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हवते पिनाकी। एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदान्ते। शनि अष्टकं विनियोगः। ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः श्रीशनैश्चरो देवता त्रिष्टुप्छन्दः श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौरवो अनन्तकौरवद्वयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः। नित्यां स्मरतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्नगाशो पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नगेन्द्राः पशवो मगेन्द्राः वन्या च कीटपतङ्गभङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्चदुर्गाविवनानि यत्र सेनानिवेशाः नमः पुरपतानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैमासगुरान्नदाने लोहेन नीलाम्बरदानतो वा श्रीरातिमन्त्रेर्निजवासवे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपूर्णजले यो योगिनां ध्यानगतोऽपि सूक्ष्मो तस्मै नमः श्रीरविनन्दनाय। अन्यदेशात् स्वगृहं प्रविष्टस्तदीयवादेश नरः सुखी स्यात्।
ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयश्रुताता हविषो हवते पिनाकी एतस्त्रिधा विगयजुषाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निवारपदं तदन्ते।